अत श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे द्विषष्टितमः सर्गः। तानुवाच हरिश्रेष्ठो हनूमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवत वानरः अहमावारयिष्यामि युष्माकं परिपन्थिनः। श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोऽङ्गदः च्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं किमङ्ग पुनरीदृशम् अङ्गदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः साधु साध्विति संहृष्टा वानराश्च पूजयन् पूजयित्वाङ्गदं सर्वे वानरा वानरर्षभम् जग्मुर्मधुवनं यत्र नदी वेगा इव द्रुतम् ते प्रविष्टा मधुवनं पालनाक्रम्य वीर्यतः अतिसर्गाच्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीम् पपुः सर्वे मधु तथा रसवत्फलमाददुः उत्पत्य च ततः सर्वे वनपालान् समागतान् ताडयन्ति स्म शतसः सक्तान् मधुवने तदा मधूनि द्रोणमत्राणि बाहुभिः परिगृह्यते पिबन्ति सहिताः सर्वे निघ्नन्ति स्म तथा परे केचित् पीत्वा पविध्यन्ति मधूनि मधुपिङ्गला मधुच्छिष्टेन केचिच्च जग्मुरन्योन्यमुत्कटाः परे वृक्षमूले तु शाखां गृह्य व्यवस्थिताः चद्धं च मदग्लाना पर्णान्यास्तीर्यशेरते उन्मत्तभूता प्लवगा मधुमत्तश्च पृष्ठवत् क्षिप्तन्ति च तदान्योन्यं स्खलन्ति च तथा परे केचित् श्वेलां प्रकुर्वन्ति केचित् कूजन्ति पृष्ठवत् हरयो मधूनामत्ता केचित् सुप्ता महीतले कृत्वा केचित् असन्त्यन्त्ये केचित् कुर्वन्ति चेतरत् कृत्वा केचित् वदन्त्यन्त्ये केचित् बुध्यन्ति चेतरत् एतच्च मधुपालाः सुप्रेष्यादधिमुखस्य तु तेऽपि तैर्वनैर्भीमैः प्रतिष्ठिता दिशो गताः जानुभिस्तु प्रकृष्टाश्च देवमार्गं प्रदर्शिताः अब्रुवन् परमोद्विग्ना गत्वा दधिमुखं वचः हनुमता दत्तवैरैर्हतं मधुवनं फला वयं च जानुभिः कृष्णा देवमार्गं च दर्शिताः ततो दधिमुखः क्रुद्धो वानपस्ततत्र वानरः हतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरिन् इहा गच्छत गच्छामो वानरान् फलदर्पितान् बलेन वारयिष्यामो मधुभक्षयतो वयम् श्रुत्वा दधिमुखस्येदं वचनं वानरर्षभाः पुनर्वीरा मधुवनं तेनैव सहसा ययुः मध्ये चैषां दधिमुख प्रगृह्य तरसा तरुं समभ्यधावद्वेगेन ते च सर्वे प्लवङ्गमाः ते शीलापादपाञ्चापि पर्वताञ्चापि वानराः गृहीत्वाभ्यगमन् क्रुद्धा यत्र ते कपिकुञ्जरा ते स्वामि वचनं वीरा हृदयेष्वसज्जतत् त्वरया शव्यधावन्तः सालतालशिलायुधाः वृक्षस्थ
तां च तलस्तां च वानरान् फलदर्पितान् व्यक्रामंस्ततो वीरापालस्त्रसहस्रशः अथ दृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवा व्यधावन्त वेगेन हनूमत्प्रमुखास्तथा संवृक्षं महाबाहुं पतन्तं महाबलम् व्यक्रं प्रहरत्र बाहुभ्यां कुपितोऽङ्गदः च न वैदेन्यम् योकोऽयं ममेति सः स्थैनं निष्पिपेशासु वेगवत् वसुधातले तवग्नबाहुर्भुजो विह्वलाः शोणितोक्षितः मुमोह सहसा वीरो मुहूर्तं कपिकुञ्जरः ससमाश्वस्य सहसा संक्रुद्धो राजमातुलः वानरान् वारयामास दण्डेन मधुमोहितान् सकथञ्चित् विमुक्तस्तै वानरैर्वानरर्षभः उवाचैकान्तमाश्रित्य भृत्यान् स्वान् समुपागतान् एते तिष्ठन्तु गच्छामो भक्तानो यत्र वानरः सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं चैवाङ्गदे दोषं सावयिष्यामि पार्थिवे अमर्षि वचनं श्रुत्वा घातयिष्यति वानरान् इष्टं मधुवनं ह्येतत् सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुर्सधम् स वानरानिमान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवः शुश्रुजनान् वध्याह्येते दुरात्मनो नृपाज्ञापरिभाविनः अमर्ष प्रभवो रोषः सफलो नो भविष्यति एवमुक्त्वा दधिमुखो वनपालान् महाबलः जगाम साहसोत्पत्य वनपालैः समन्वितः निमिषेऽन्तरमात्रेण सहितो वनालयः सहस्रांशु सुतो धीमान् सुग्रीवो यत्र वानरः रामं च लक्ष्मणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगतिम् आकाशान्निपपातः सन्निपत्य महावीर्यः सर्वैस्तैः परिवारितः हरिर्दधिमुखः पालैः पालानां परमेश्वरः दीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभौ मूर्ध्ना चरणौ प्रीत्य पीडयत् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे द्विषष्टितमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे त्रिषष्टितमः सर्गः। ततो मूर्ध्ना निपतितं वानरं वानरर्षभः दृष्ट्वैत्वबोद्विग्नहृदयो वाक्यमेतुदावचाः उत्तिष्ठोत्तिष्ठ कस्मात् त्वं पादयोः पतितो मम अभयं ते भवेद्वीरा सर्वमेवाविधीयताम् किं सम्प्रमादितं कृत्स्नं ब्रूहि यद्वक्तुमर्हसि कच्चिन्मधुवने स्वस्ति श्रोतुमिच्छामि वानरा स तु विश्वासितस्तेन सुग्रीवेण महात्मना उत्थाय स महाप्राज्ञो वाक्यं दधिमुखो ब्रवीत् नैवर्क्ष राजसा राजान् न त्वया नापि वालिनाम् वनं निःस्पृष्ट पूर्वं हि भक्षितं तच्च वानरैः येभिः प्रदिश्यताच्चैव वानरा वनरक्षिभिः
मधुन्यचिन्तयित्वेमान् भक्षयन्ति पिबन्ति च शिष्टमात्रापविद्यन्ति भक्षयन्ति तथा परे निवार्यमाणास्ते सर्वे भ्रुवौ दर्शयन्ति हि इमे हि संरब्धतरास्तदा तैः सम्प्रदर्शिताः वारयन्तो वनात्मास्तात् क्रुद्धैर्वानरपुङ्गवैः ततस्तैर्बहुभिर्वीरैर्वानरैर्वानरर्षभः संरक्तनयनैः क्रोधात् दरयः प्रविचालिताः प्राणभिर्निहता केचिज्जानुभिराहताः प्रकृष्टा च यथा कामं देवमार्गं च दर्शिताः एवमेते हताः शूरास्त्वयि तिष्ठति भर्तरि कृत्स्नं मधुवनं चैव प्रकामं तैः प्रभक्ष्यते एवं विज्ञाप्यमानं तं सुग्रीवं वानरर्षभम् अपृच्छत्तं महाप्राज्ञो लक्ष्मणपरवीरः किमयं वानरो राजां वनपः प्रत्युपस्थितः कं चार्धमिति निर्दिश्य दुःखितो वाक्यमब्रवीत् एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना लक्ष्मणं प्रत्युवाचेदं वाक्यं वाक्यविशारदः आर्यलक्ष्मण सम्प्राह वीरो दधिमुखः कपिः अंगद प्रमुखैर्वीरैर्भक्षितं मधुवानरैः विचित्य दक्षिणामासाम् अगतैर्हरिपुङ्गवैः नैषामकृतकृत्यानाम् ईदृशस्युद्धुपक्रमः आगतैश्च प्रमिततं यथा मधुवनं हितैः दर्शितं च वनकृत्स्नम् उपयुक्तं च वानरैः वनं यदापि पन्नास्ते साधितं कर्म वानरैः दृष्टा देवी न सन्देहा न चान्येन हनुमता न ह्यन्यः साधने हेतु कर्मणोऽस्य हनुमतः कार्यसिद्धिर्मतिश्चैव तस्मिन् वानरपुङ्गवे व्यवसायच्च वीर्यञ्च श्रुतं चापि प्रतिष्ठितम् जाम्बवान् यत्र नेता स्यात् अंगदच्च महाबलः हनूमां चाप्यधिष्ठात न तस्य गतिरन्यथा अंगद प्रमुखैर्वीरैर्हतं मधुवनं किल वारयन्तच्च सहितास्तदा जानुभिराहताः एतदमयं प्राप्तं वक्तुं मधुरवागिह नाम्ना दधिमुखो नाम हरिप्रख्यातमविक्रमः दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः अभिगम्य तथा सर्वे पिबन्ति मधुवानराः न चाप्य दृष्ट्वा वैदेहीं विसृता पुरुषर्षव वनं दत्तवरं दिव्यं दर्शयेयुर्वनौकसः ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः श्रुत्वा कर्णसुकां वाणीं सुग्रीववदनाच्युतां प्राहृष्यत स्भृशं रामो लक्ष्मणश्च महाबलः श्रुत्वा दधिमुखस्येदं सुग्रीवस्तु प्रहृष्य च वनपालं पुनर्वाक्यं सुग्रीवः प्रत्यभाषत प्रीतोऽस्मि सोऽहं यद्भुक्तं वनं तैः कृतकर्मभिः मर्षितं मर्षणीयं च चेष्टितं कृतकर्मणाम् इच्छामि शीघ्रं हनूमत् प्रधानान् शाखामृगांस्तान् मृगराजदर्पान् द्रष्टुं कृतार्थान् सह राघव्यां श्रोतुं च सीतादिगमे प्रयत्नम्
प्रीतिस्पीताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्धौ वानराणां च राजा अंगै संहृष्टै कर्म सिद्धिं विदित्वा बाह्वारासन्नां सोतिमात्रं ननन्द इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 63तमः सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 64तमः सर्गः। सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं चाभ्यवादयत् स प्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहितैः शूरैर्दिवमेवोत्पपातः स याथैवागतः पूर्वं तदैव त्वरितं गतः निपत्य गगनात् भूमौ तद्वनं प्रविवेशः स प्रविष्टो मधुवनं ददर्श हरियूथपान् विमुदानुत्थितान् सर्वान् मेहमानान् मधुदकम् उवाच वचनं श्लक्ष्णम् इदं हृष्टवदङ्गदम् सौम्य रोषो न कर्तव्यो यदेभिरभिवारितः अज्ञानाद्रक्षभिः क्रोधात् भवन्तः प्रतिषेधिताः यवराज्यस्त्वमीशश्च वनस्यास्य महाबला मौर्क्यात् पूर्वं कृतो दोषस्तं भवान् क्षन्तुमर्हति आख्यातं हि मया गत्वा पितृव्यस्य तवानघु इहोपयातं सर्वेषाम् एतेषां वनचारिणां सत्वदागमनं श्रुत्वा सहैभिर्हरियूथपैः प्रवृष्टो न तु रुष्टोऽसौ वनं श्रुत्वा प्रदर्शितम् प्रवृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रं प्रेषय सर्वास्तान् इति होवाच पार्थिवः श्रुत्वा दधिमुखस्येदं वचनं श्लक्ष्मङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यं वाक्यविशारदः शङ्के श्रुतोऽयं वृत्तान्तो रामेण हरियूथपा तक्षमं नेह न सातुं कृते कार्ये परन्तपाः पीत्वा मधु यथा कामं विश्रान्ता वनचारिणः किं शेषं गगनं तत्र सुग्रीवो यत्र मे गुरुः सर्वे यथा मां वक्ष्यन्ति समेत्य हरियूथपाः तथास्मि कर्ता कर्तव्ये भवद्भिर्परवानहम् नाज्ञापयितुमीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं दर्शयितुं मया ब्रुवत्तच्चाङ्गदस्त्येवं श्रुत्वा वचनमव्ययम् प्रहृष्टमनसो वाक्यम् इदमूचुर्वनौकसः एवं वक्ष्यति को राजन् प्रभुः सन् वानरर्षभा ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते तव चेदं सुसदृश्यं वाक्यं नान्यस्य कस्यचित् सन्ति हर्हि तवाख्याति भवष्यच्चुभयोग्यताम् सर्वे वयमपि प्राप्तस्तत्र गन्तुं कृतक्षणाः स यत्र हरवीराणां सुग्रीवः पतिरव्ययः त्वया ह्यान्तुकैर्हरिभिर्नैव शक्यं पदात्पदम् द्विचन्दुग्धं हरिश्रेष्ठभ्रूमः सत्यमिदं तु ते एवं तु वदातां तेषाम् अङ्गद प्रत्यभाषत भाडं गच्छामयुत्युक्त्वा
कृत्वा कम्पत्पेतुर्महाबलाः उत्पतनन्तमनुत्पेतुः सर्वे ते हर्यूथपाः कृत्वाकाशं निराकाशं यन्त्रोत्क्षिप्ता इवाचलाः अंगदं पुरतः कृत्वा हनुमन्तं च वानरम् तेम्भरं साहसोत्पत्य वेगवन्तः प्लवङ्गमाः विनदन्तो महानादं गणावातेरिता यथा अंगदे समनुप्राप्ते सुग्रीवो वानराधिपः उवाच शोकोपहतं रामं कमललोचनम् समाश्वसहि भद्रन्ते दृष्टा देवि न संशयः नागन्तुमिह शक्यं तैरतीते समये हिनः न मत्सकाशामगच्छेत् कृत्ये हि विनिपातिते युवराजो महाबाहुः प्लवतां प्रवरोऽङ्गदः यच्चप्यकृतकृत्यानाम् ईदृशस्यादुपक्रमः भवेत् स दीनवदनो भ्रान्तविप्लुतमानसः पितृपैतामहं चैतत्पूर्वकैरभिरक्षितं न मे मधुवनं हन्यात् अहृष्टप्लवगेश्वरः कौसल्या सुप्रजा रामसमाश्वसिः सुवृता दृष्टा देवि न सन्देहो न चान्येन हनुमता न ह्यन्यः कर्मणो हेतुः साधनेस्य हनुमतः हनुमतिः सिद्धिश्च मतिश्च मतिसत्तमा व्यवसायच्च वीर्यञ्च सूर्ये तेज इव ध्रुवम् जाम्बवान् यत्र नेता स्यात् अंगदच्च बलेश्वरः हनुमाञ्चप्यधिष्ठिता न तस्य गतिरन्यथा मा भुच्चिन्ता समायुक्तः सम्प्रत्यमितविक्रमं ततः किल किलाशब्दं शुश्रूवासान्नमं भरे हनुमत्कर्म दृप्तानां नर्धतां काननौकसाम् किष्किन्धामुपयातानां सिद्धिं कथयतामिव ततः श्रुत्वा निनादं तं कपीनां कपिसत्तमः अयातं चिन्तलाङ्गूलः शोभवृद्धष्टमानसः आजुग्मुस्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अंगदं पुरतः कृत्वा हनुमन्तं च वानरम् तेङ्गद प्रमुखा वीरः प्रहृष्टाश्च मुदान्विता निपेतुर्हरिराजस्य समीपे राघवस्य च हनुमान् च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवाय न्यवेदयत् दृष्टा देवीति हनुमद्वदनादामृतोपमम् आकर्ण्य वचनं रामो हर्षमापसलक्षणः निश्चितादस्तत्तस्मिन् सुग्रीवो पवनात्मजे लक्ष्मण प्रीतिमान् प्रीतं बहुमनादवैक्षत प्रीत्या च रममाणोऽथ राघवः परवीरः बहुमानेन महता हनुमन्तमवैक्षत इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 64तमः सर्गः।